सुहृदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्त प्रसन्न वरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करिरूपाय ते नमः। विश्वरूपा स्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायक। त्वां विघ्नशत्रुदलनेति च सुन्दरेति भक्तप्रियेति सुखदे ति फलप्रदेति विद्याप्रदेत्यघहरेति च ये स्तुवन्ति तेभ्यो गणेश वरदो भव नित्यमेव। त्वां वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया समोहितं देवि समस्तमेतत् त्वां वै प्रसन्न भुवि मुक्तिहेतु। ॐ भर्वस्वा गणेश अम्बिकाभ्यां नमः। प्रार्थना प्रभु नमस्कारं समर्पयामि।